श्रीगणेशाय नमः। ॐ कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं नितम्बजितभूधरां सुरनितम्बिनिसेवितां नवाम्बुरुहलोचनामभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लकीधारिणीं महार्हमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणीं विशदलोचनीं चारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुचभरोल्लसन्नमालया कुचोपमितशैलया गुरुकृपालसदवेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घननीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थितां षडम्बुरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुचाञ्चितविपञ्चिकां कुटिलकुन्तलालङ्कृतां कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसि जारीसम्मोहिनीं मतङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये स्मरेत् प्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मधुविघूर्णनेत्रां चलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपना मलकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीं मरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मराम्यम्बिकाम् पुरन्दरपुरन्ध्रिका चिकुरबन्धुशैरन्ध्रिकां पितामहपतिव्रतां पटुपटिरचर्चारतां मुकुन्दरमणिं मणिलसदलङ्क्रियाकारिणीं भजामि भुवनम्बिकां सुरवधूटिकाचेटिकां सुरवधूटिकाचेटिकाम् श्री त्रिपुरसुन्दरी स्तोत्रम संपूर्णम्।